सर्वेभ्यो नमो नमः। मित्राणि, विगते पाठे वयम् अर्थावबोधः इति विषयस्य अंतर्गतं लक्षणायाः स्वरूपम्, अभिधातः तस्याः पार्थक्यं च ज्ञातवन्तः। अद्य वयं लक्षणायाः षोडश भेदान् ज्ञास्यामः। साहित्यदर्पणकारस्य आचार्य विश्वनाथस्य अनुसारं लक्षणायाः 80 भेदाः भवन्ति। तेषु प्रथमं द्वौ उपादानलक्षणा लक्षणलक्षणा च भवतः। सर्वप्रथमम् उपादानलक्षणायाः विषये जानीमः। मुख्यार्थस्येतराक्षेपो वाक्यार्थेऽन्वयसिद्धये स्यादात्मनोऽप्युपादानाद् एषोपादानलक्षणा। अर्थात यत्र कुत्रापि तात्पर्यसिद्धये वाक्यार्थे मुख्यार्थस्य इतरस्य अर्थस्य आक्षेपः क्रियते स एव उपादानलक्षणा भवति। अस्य नाम उपादानलक्षणा एतदर्थम् अस्ति यतो हि अत्र मुख्यार्थस्य अपि उपादानम् अर्थात ग्रहणं भवति। यथा रूढौ उपादानलक्षणायाः उदाहरणं श्वेतो धावति। वयम् अश्वानां धावनसमये कश्चित् श्वेतः अश्वः धावति तदा प्रयोगं शृणुमः, श्वेतो धावति। अत्र श्वेतः तु गुणः जडः भवति, तस्य धामने असमर्थतया मुख्यार्थस्य बाधा अस्ति। अतः अन्वयसिद्धये श्वेतः श्वेतवर्णस्य अश्वस्य आक्षेपं करोति। अत्र हेतुः रूढिः अस्ति। एवमेव प्रयोजनवत्याः उदाहरणं कुन्ताः प्रविशन्ति। अत्रापि कुन्ताः जडाः स्वयं प्रवेष्टुं न शक्नुवन्ति। अतः ते अन्वयसिद्धये कुन्तधारिणः पुरुषान् आक्षिपन्ति। अत्र हेतुः कुन्तानाम् अतिगहनत्वसूचनम् अस्ति, तदेव अत्र प्रयोजनम् अस्ति। प्रतीतिकृत सारोपा इयमेव रूपकालङ्कारस्य बीजम् अस्ति। द्वितीयायाः लक्षणायाः लक्षणम् अस्ति अर्पणं स्वस्य वाक्यार्थे परस्यान्वयसिद्धये उपलक्षणहेतुत्वाद् एषा लक्षणलक्षणा। अर्थात यत्र परार्थस्य अन्वयसिद्धये मुख्यार्थः स्वार्थं समर्प्य परार्थस्य उपलक्षणमात्रं भवति सा लक्षणा लक्षणलक्षणा कथ्यते। रूढौ लक्षणलक्षणयाः उदाहरणं कलिङ्गः साहसिकः। अत्र कलिङ्गशब्दस्य वाच्यार्थः कलिङ्गदेशः अस्ति, किन्तु अन्वयसिद्धये कलिङ्गशब्दः स्वार्थं परित्यज्य स्वार्थेन सम्बद्धान् कलिङ्गदेशवासिनः पुरुषान् आक्षिपति। अत्र हेतुः रूढिः अस्ति। प्रयोजनवत्याः लक्षणलक्षणायाः उदाहरणं चिन्तयामः। यथा
गंगायां घोषः अथवा उपकृतं वहु तत्र किमुच्यते सुजनता प्रथिता भवता परम विदधतीदृशमेव सदा सखे सुखितमास्व ततः शरदा शतम्। अत्र कश्चित् पुरुषः अपकारिणं पुरुषं प्रति वदति, भवता बहु उपकृतं, तत्र किम् उच्यते, भवता परम सुजनता प्रथिता, ततः सखे ईदृशम् एव विदधत् सदा शरदां शतं सुखितम् आस्व। अत्र अपकारणं प्रति कथितानि उपकृतं, सुजनता, सुखितं, शरदां शतम् आस्व एतानि पदानि स्वमुख्यार्थं परित्यजन्ति। अतः मुख्यार्थस्य बाधा अस्ति। अग्रे एतानि पदानि उपकृतम् अर्थात अपकृतं, सुजनता अर्थात दुर्जनता, शरतां शतं सुखितम् आस्व कदापि सुखं न प्राप्नुहि इति लक्ष्यार्थं द्योतयन्ति। अत्र अपकारिणं प्रति अपकारस्य आधिक्यस्य प्रकटनम् एव लक्षणायाः हेतुः। एतयोः एव जहत्स्वार्था अजहत्स्वार्था च अन्ये नाम्नि। लक्षणलक्षणायां मुख्यार्थः तात्पर्यार्थं सेद्धुं स्वार्थं त्यजति। अतः एषा लक्षणा जहत्स्वार्था लक्षणा इत्यपि कथ्यते। एवमेव उपादानलक्षणायां स्वार्थः अपि तात्पर्यबोधनसमये अंगरूपेण उपस्थितः भवति। अतः उपादानलक्षणा अजहत्स्वार्था लक्षणा इति कथ्यते। साम्प्रतं रूढौ उपादानलक्षणा, रूढौ लक्षणलक्षणा, प्रयोजने उपादानलक्षणा, प्रयोजने लक्षणलक्षणा च एतेषां चतुर्णां लक्षणायाः भेदानां पुनः अपि प्रत्येकं भेदद्वयं भवति। तौ भेदौ स्तः सारोपा साध्यवसाना च। तत्र सारोपा साध्यवसाना च विषयस्यानिगीर्णस्यान् यतात्म्य प्रतीतिकृत सारोपास्यान्निगीर्णस्य मता साध्यवसानिका। अर्थात विषयिणा अनिगीर्णस्य विषयस्य तेनेव सा तादात्म्य प्रतीतिकृत सारोपा। अनाच्छादित स्वरूप विषयस्य अर्थात उपमेयस्य अन्येन उपमानेन सह अभेद ज्ञानं कारयित्री लक्षणा सारोपा कथ्यते। इयमेव रूपकालंकारस्य बीजं भवति। निगीर्णस्वरूपस्य विषयस्य आच्छादितस्य विषयिणा सह अभेद ज्ञानं कारयित्री लक्षणा साध्यवसाना कथ्यते। अनिगीर्णस्वरूपस्य पदार्थस्य अन्यतादात्म्य प्रतीतिः आरोपः। अनिगीर्णस्वरूपस्य पदार्थस्य अन्यतादात्म्य प्रतीतिः आरोपः भवति।
अर्थात वाक्ये यस्य प्रकृतस्य पदार्थस्य उपमानस्य मुखादिकस्य स्वरूपं स्पष्टतया निर्दिश्यते तत्स्वरूपम् अप्रकृतेन पदार्थेन उपमानेन चंद्रादिना न निगीर्यते अपितु तेन सह तादात्म्य प्रतीतिः अर्थात अभेद ज्ञानं भवति सह एव आरोपः भवति। यथा सिंहो माळवकः अत्र बालकस्य निर्देशः अस्ति तस्य सिंहेन सह अभेद ज्ञानं प्रदर्शितम् अस्ति। अतः इदं सारोपायाः उदाहरणम् अस्ति। अपरा साध्यवसाना विषय निगरणेन विषयणो अभेद प्रतिपत्तिः अध्यवसानम्। विषयस्य निगरणं कृत्वा तेन सह विषयिणः अभेद प्रतिपादनम् एव अध्यवसायः कथ्यते। यथा सिंहः अत्र बालकस्य वाक्ये पृथक् निर्देशं न कृत्वा सिंहेन सहैव तस्य अभेदज्ञानं कारितम् अस्ति। इयं साध्यवसाना लक्षणा अतिशयोक्ति अलङ्कारस्य बीजम् अस्ति। रूढौ उपादानलक्षणा सारोपायाः उदाहरणम्। अश्वः श्वेतो धावति। अत्र हि श्वेत गुणवान् अश्वः अनिगीर्णस्वरूपः, यतो हि तस्य पृथक् रूपेण निर्देशः कृतः अस्ति। सः स्वस्मिन् समवेतं समवाय संबंधेन विद्यमानं श्वेतवर्णं गुणं तेन सह अभेद ज्ञानं कारयति। समवेत गुण तादात्म्येन प्रतीयते। अतः अयम् आरोपः। प्रयोजने उपादानलक्षणायाः सारोपायाः उदाहरणम्। एते कुन्ताः प्रविशन्ति। अत्र एतत् सर्वनाम्ना कुन्तधारिणां पुरुषाणां निर्देशः कृतः अस्ति। कुन्तैः सह तेषाम् अभेदप्रतीतिः भवति। अतः अयम् आरोपः। लक्ष्यार्थेन सह कुन्तानामपि प्रतीतिः अस्ति। अतः उपादानम् अस्ति। अनेन कुन्तानाम् अतिगहनत्वं सूच्यते, तदेव प्रयोजनम् अस्ति। रूढौ सारोपा लक्षणलक्षणायाः उदाहरणम्। कलिंगः साहसिका। अत्र कलिंगशब्दः कलिंगदेशवासिनः उपलक्षणम् अस्ति। अतः इयं लक्षणलक्षणा अस्ति। पृथक् निर्दिष्टेन पुरुषेण सह अभेद प्रतीति कारणात् इयं सारोपा। प्रयोजनाभावात् प्रसिद्धि कारणाच्च इयं रूढी अस्ति। अत्र पुरुषस्य कलिंगदेशस्य च आधाराधेय भाव संबंधः लक्षणायाः प्रयोजकम् अस्ति। प्रयोजने सारोपा लक्षणलक्षणायाः उदाहरणम्। आयुर्घृतम्। यद्यपि घृतम् आयुषः कारणम् अस्ति, आयुः नास्ति, तथापि कार्य कारणभाव संबंधेन अत्र आयुषः संबंधिना घृतेन सह आयुषः अभेद प्रतीतिः भवति। अतः इयं लक्षणलक्षणा अस्ति। घृतम् अन्येषां वस्तूनाम् अपेक्षया विलक्षणतया आयुः उत्पादयति।
अभ्यभिचाराच्च आयुषः कारणम् इदमेव द्योतनं लक्षणायाः प्रयोजनम् अस्ति। अतएव इयं प्रयोजनवती लक्षणा। शब्दार्थेन सह अन्य संबंधानाम् उदाहरणानि। राजा असौ गच्छति। राज संबंधी कश्चित् पुरुषः गच्छति तदा अयं प्रयोगः अस्ति। अत्रापि सारोपा प्रयोजनवती लक्षणा। असौ पदेन विषयस्य पृथक् निर्देशः अस्ति। तस्य राज्ञा सह अभेदप्रतीतिः, अतः सारोपा। राजशब्दः राजसम्बन्धिनः उपलक्षणमात्रम् अस्ति। अस्य पुरुषस्य सम्पत्त्यादिकस्य आधिक्यद्योतनं लक्षणायाः प्रयोजनम् अस्ति। अत्र स्वस्वामिभाव सम्बन्धः लक्षणायाः प्रयोजकम् अस्ति। हस्तोऽयं। हस्तस्य अग्रभागः हस्तोऽयं कथ्यते। इदं रूढौ सारोपा लक्षणाया उदाहरणम् अस्ति। अत्र अवयवी भाव संबंधः। अयं शब्देन निर्दिष्टस्य अग्रभागस्य हस्तेन सह अभेदारोपः। हस्तशब्दः उपलक्षणमात्रं, लक्षणायाः कारणं प्रसिद्धिः, नात्र किमपि प्रयोजनम्। अन्यदुदाहरणम् अस्ति ब्राह्मणोऽपि तक्षासौ। इदं प्रयोजनवत्याः सारोपा लक्षणायाः उदाहरणम् अस्ति। तक्षस्य सर्वेषु कार्येषु प्रावीण्यद्योतनम् अस्याः लक्षणायाः प्रयोजनम् अस्ति। अत्र तात्कर्म्यसम्बन्धः अस्ति, यतो हि ब्राह्मणः तक्षस्य कार्यं करोति। अमी इन्द्राः। इदं प्रयोजनवत्याः सारोपा लक्षणायाः उदाहरणम्। अत्र इन्द्रेण समं पूज्यत्योतनम् अस्य प्रयोजनम् अस्ति। तादर्थ्यसम्बन्धः अस्ति। साध्यवसाना। साम्प्रतं साध्यवसानायाः उदाहरणानि। अस्याः चतुर्णां भेदानाम् उदाहरणानि पूर्वोक्तानि एव सन्ति। यथा रूढौ साध्यवसानायाः उपादानलक्षणायाः उदाहरणम् अस्ति श्वेतो धावति। प्रयोजने साध्यवसानायाः उपादानलक्षणायाः उदाहरणं कुन्ताः प्रविशन्ति। रूढौ साध्यवसानायाः लक्षणायाः उदाहरणं कलिङ्गः साहसिकः। प्रयोजने साध्यवसानायाः लक्षणायाः उदाहरणं गङ्गायां घोषः। पूर्वोक्ताः अष्टविधाः लक्षणाः पुनः द्विविधा भवन्ति। तौ भेदौ स्तः शुद्धा गौड़ी च। शुद्धा सादृश्येतर संबंधा, शुद्धास्ता सकला अपि। गौण्याः लक्षणमस्ति सादृश्यास्तु मता गौण्यास्तेन षोडश भेदिताः। अर्थात पूर्वोक्तासु अष्टविधासु लक्षणासु यदि संबंधः सादृश्यात् अन्यः भवति तदा सा लक्षणा शुद्धा कथ्यते। यदि तत्र सादृश्य संबंधः एव भवति तदा सा लक्षणा गौड़ी भवति। एवं प्रकारेण लक्षणायाः षोडश भेदाः भवन्ति।
सादृश्यात् भिन्नाः सम्बन्धाः कार्यकारणभावादिसम्बन्धाः भवन्ति। तेषाम् उदाहरणानि प्रदत्तानि सन्ति। रूढौ गौडीसारोपायाः उपादानलक्षणायाः उदाहरणम् एतानि तैलानि हेमन्ते सुखानि। अत्र तैलशब्दस्य मुख्यार्थः भवति तिलेभ्यः उत्पन्नः स्नेहः। अस्मिन् उदाहरणे तस्य मुख्यार्थस्य अपि तिलतैलस्य सार्षपादिकतैलैः सह उपादानम् अस्ति। अतः उपादानलक्षणा। अत्र अस्य प्रयोगस्य किमपि प्रयोजनं नास्ति, अतः रूढी अस्ति। एतत् शब्देन विषयस्य निर्देशः अस्ति, अतः सारोपा अस्ति। प्रयोजने गौडी सारोपायाः उपादानलक्षणायाः उदाहरणम् एते राजकुमाराः गच्छन्ति। अत्र एतेन पदेन विषयस्य निर्देशः, अतः सारोपा। अत्र राजकुमाराणाम् अपि उपादानम् अस्ति, अतः उपादानलक्षणा। अन्येषां कुमाराणाम् अपि राजकुमारैः समः श्रेष्ठत्वं लक्षणायाः प्रयोजनम् अस्ति। सादृश्यसम्बन्धः अस्याः प्रयोजकम् अस्ति। पूर्वोक्ताभ्यां द्वाभ्याम् उदाहरणाभ्यां यदि वयं विषयवाचकम् एतत् पदं निस्सारयामः, तदा एते लक्षणलक्षणायाः उदाहरणे भवतः एतदेव प्रदर्श्यते। रूढौ गौडीसारोपायाः लक्षणलक्षणायाः उदाहरणम् राजा गौडेन्द्रं कण्टकं शोधयति। अत्र कण्टक शब्दस्य मुख्यार्थः कण्टकः भवति। अत्र सः गौडेन्द्र शब्देन राजविशेषेण सह समानाधिकरण्यसम्बन्धेन अनुत्पन्नः अस्ति। अतः कण्टक शब्दः सादृश्यसम्बन्धेन कण्टक इव दुःखदायिनः क्षुद्रशत्रोः उपलक्षणम् अस्ति। अत्र मुख्यार्थस्य उपादानं नास्ति। गौडेन्द्र शब्देन विषयस्य पृथक् निर्देशेन आरोपः अस्ति। कण्टक शब्दे क्षुद्रशत्रोः प्रसिद्धि कारणात् रूढी अस्ति। प्रयोजने गौडीसारोपायाः लक्षणलक्षणायाः उदाहरणम् गौर्वाहीकः। वाहीकप्रदेशवासिनः कस्यचित् जनस्य मूर्खतां दृष्ट्वा कस्यचित् अपरस्य उक्तिः अस्ति वाहीकः गौः। अत्र गोशब्दः सादृश्यसम्बन्धेन वाहीकं लक्षयति, अतः गौडीलक्षणा। वाहीकस्य आत्यन्तं मूर्खत्वद्योतनम् अस्य प्रयोजनम्। एताभ्यां द्वाभ्याम् उदाहरणाभ्यां विषयवाचकं गौडेन्द्रं वाहीकं च यदि निस्सारयामः, तदा एते साध्यवसानायाः उदाहरणे भवतः। केवलं गौः कथनेन केषाञ्चन जनानां मतेन अर्थज्ञानं न भवेत्, अतः अन्यत् उदाहरणं गौः जल्पति अस्ति। इयं गौडीलक्षणा गुणस्य योगात् गौडी कथ्यते। प्रथमा उपचाराभावात् शुद्धा कथ्यते। उपचारस्य लक्षणम् उपचारो हि नाम अत्यन्तं विषकलितयोः शब्दयोः पदार्थयोः सादृश्यातिशयमहिम्ना भेद प्रतीतिस्थगनम् यथा अग्निर्माळवकः।
अत्यंत भिन्नयोः अत्यंत निराकांक्षयोः द्वयोः पदार्थयोः भेद ज्ञानस्य सादृश्यातिशय कारणात् निगूहनम् एव उपचारः यथा अग्निर्माळवकः इत्येतयोः। शुक्लपटयोस्तु नात्यंत भेद प्रतीतिः तस्मादेवम् आदिषु शुद्धैव लक्षणा। साम्प्रतं लक्षणायाः एतान् षोडश भेदान् नामोदाहरणैः सह गणयाम। यथा नाम रूढ़ौ शुद्धा सारोपा उपादान लक्षणा अश्वः श्वेतो धावति। रूढ़ौ शुद्धा साध्यवसाना उपादान लक्षणा श्वेतो शोभते। रूढ़ौ शुद्धा सारोपा लक्षण लक्षणा कलिंगः पुरुषः युध्यते। रूढ़ौ शुद्धा साध्यवसाना लक्षण लक्षणा कलिंगः साहसिकः। रूढ़ौ गौड़ी सारोपा उपादान लक्षणा एतानि तैलानि हेमन्ते सुखानि। रूढ़ौ गौड़ी साध्यवसाना उपादान लक्षणा तैलानि हेमन्ते सुखानि। रूढ़ौ गौड़ी सारोपा लक्षणा राजा गौड़ेन्द्रं कंटकं शोधयति। रूढ़ौ गौड़ी साध्यवसाना लक्षणा राजा कंटकं शोधयति। प्रयोजने शुद्धा सारोपा उपादान लक्षणा एते कुंताः प्रविशन्ति। प्रयोजने शुद्धा साध्यवसाना उपादान लक्षणा कुंताः प्रविशन्ति। प्रयोजने शुद्धा सारोपा लक्षणा आयुर्घृतम्। प्रयोजने शुद्धा साध्यवसाना लक्षणा गंगायां घोषः आयुर्वा। प्रयोजने गौड़ी सारोपा उपादान लक्षणा एते राजकुमारा गच्छन्ति। प्रयोजने गौड़ी साध्यवसाना उपादान लक्षणा राजकुमारा गच्छन्ति। प्रयोजने गौड़ी सारोपा लक्षणा गौर्वाहिकः। प्रयोजने गौड़ी साध्यवसाना लक्षणा गौरयं गौर्जल्पति वा। एवं प्रकारेण वयम् अद्य लक्षणायाः लक्षणम् अभिधाता तस्याः वेदान् लक्षणायाः षोडश भेदान् च ज्ञातवन्तः। श्वः वयं लक्षणायाः अन्यान् भेदान्